श्रीगणेशाय नमः नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासस्मरे नित्यम् कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकम् नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं गजाननं द्वादश एतानि नामानि त्रिसिन्धेयः पठे न च विघ्नभयन्तस्य सर्वसिद्धिकरं परम् विद्यार्ति लभते विद्यां लभते धनं पुत्रार्ति लभते पुत्रान् लभते गतिं जपेत् गणपतिं स्तोत्रं षड्भिरमासैर्फलं लभेत् संवत्सरेण च सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत्सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्